नमस्ते पुष्पक्षितं समर्पयामि। ओम केशवाय नमः, ओम नारायणाय नमः, ओम माधवाय नमः, हस्तो प्रक्षालनम गोविंदाय नमो नमः। ओम पवित्र पवित्रो वा सर्वावस्थांगतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तर शुचिः पुण्डरीकाक्ष पुनातु पुण्डरीकाक्ष पुनातु। ओम पवित्रे स्तोपैषणव्यौ सवितुर्वः प्रसव उत्पोन नक्षत्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्र पदे पवित्र पूतस्य जदगामः पुने तच्छगे अम्मा। ओम हरि ओम आनो भद्राः क्रतवो जन्तु विश्वादो नवदासो अपरितास उद्भिदाः देवानो जाता सदा मृद्वृधे आसन्नपरायो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिरिजो यादान् देवानागुमरा तिरविनो निर्वर्तताम्नो देवानागुमसखियामुपासे धीमाभयं देवान आयुः प्रतिरन्तो जीवसे तान् पूर्वया निविदाहु महे वयं भग नितरामादितिं दक्षामस्त्रिदम् अर्जमाणं सूर्यगो सोममस्विना सरस्वतीना सुभगामयस्करता तन्नो वातो मयो भूतो वेगाजन्तन्नवादा पृथिवी तदपिदाद्यो तद्ग्रावाणः सोमसुतो मयो भुवस्तादस्मिन् श्रेणोदन्त्रस्यायाचुवम्मातमीशान जगतस्तस्थो कस्मादिन्द्रियञ्जिन्ममवसे धूमहे वयं पूगानो जथा भेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्ताये स्वस्ति न इन्द्रो वेदस्रवाः स्वस्ति नः पूगा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रेगदस्वा मरुतः वृष्णिमातरः शुभञ्जावानो विदधे कुजगमयः अग्निर्जिह्वामनवः सूरचक्षुषु विश्वेनो देवा अवसावमन्येह भद्रं कर्णेभिः शृणुयाम देव भद्रं पश्येमाक्षभिर्जचतराः श्रीरैराङ्गैतुष्टो वागुंसस्तनो बिर्भ्यसे महि देवहितं जनायुः सतमिन्नु शरदो अन्तिदेवा चतरानश्चकरा जरसन्तनो नाम पुतरासो चतरपितरो भवन्ति मानो मदयारिरिखदायुर्गन्तो अदितिर्द्योरदितिरन्तरिक्षमदितिर्माता सविता सपुतराः विश्वे
अदितिः पञ्चजन अदितिर्जातमदितिर्जानितवम् द्योः शान्तिरन्तरिक्षको शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेव यतो यतः समीहसे ततो नो अभयं कुरु चण्डः कुरु प्रजाभ्यो भयं नः पशुभ्यः शान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु। सुमुखस्य एकदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि आपणे चोडयागपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्धार्थं पूजितो यः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय ततो हरि तदेव लग्नं सुदेवं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते लाभस्ते राजस्ते साम्पुदस्ते साम्पराज्य येषां देवस्यामो यत्र योगेश्वरः कृष्णो प्रभातो धनुर्धरः तत्र सेवये भूतर्भुवानि जन्मतिर्मम अनन्याश्रितयन्तो मायेजना परिवासते तेषामित्वाभिभूतानां योगक्षेममहामहम् शेषकल्याणं भाजन्यत्र जायते पुरुषं तवचं नित्यं भजामि सर्वं हरि सर्वेश्वरम्भकारेषु नेत्रे भुवनेश्वर देवासिरन्तरासे वन्दे कासे गुहारङ्गं भवानी नैकर्णिकं वक्रतुण्डमहाकाय सूर्यकोटि समर्पं निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्मभागो महेश्वरं सरस्वती प्रणम्यामि सर्वकार्येषु